हरि ओं नमस्कारः शुभसायं शब्दधातु परिचयकक्षायां भवतां सर्वेषां स्वागतमस्ति। गतासु कक्षासु वयं सर्वे मिलित्वा शब्दानां धातूनां कण्ठस्थं कुर्वन्तः स्मः। अद्यापि वयं तेषां कण्ठस्थं कुर्मः। आदौ वयं भगवत्याः स्तुतिं कुर्मः। प्रार्थनां कृत्वा कक्षायाः आरम्भं कुर्मः। प्रार्थनास्थितौ उपविशामः, प्रार्थनां कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पुनरेकवारं सर्वेभ्यः स्वागतमस्ति। वयं द्वितीयसोपाने विद्यमानान् शब्दान् पठन्तः स्मः। तत्रापि वयं बहून् शब्दान् पठितवन्तः। इदानीं पुनः एकवारं तेषां मननं कृत्वा अर्थात् पुनस्मारणं कृत्वा वयम् अग्रे गच्छामः। अहं वदामि, मया सह भवन्तः अपि वदन्तु। चकारान्तः पुंलिङ्ग जलमुच् शब्दः, जलमुक् जलमुचौ जलमुचः इति प्रथमा। हे जलमुक् हे जलमुचौ हे जलमुचः इति संबोधना। जलमुचं जलमुचौ जलमुचः इति द्वितीया। जलमुचा जलमुग्भ्यां जलमुग्भिः इति तृतीया। जलमुचे जलमुग्भ्यां जलमुग्भ्यः इति चतुर्थी। जलमुचः जलमुग्भ्यां जलमुग्भ्यः इति पंचमी। जलमुचः जलमुचोः जलमुचाम् इति षष्ठी। जलमुची जलमुचोः जलमुक्षु इति सप्तमी। जकारान्तः पुंलिङ्ग वणिज् शब्दः, वणिक् वणिजौ वणिजः इति प्रथमा। हे वणिक् हे वणिजौ हे वणिजः इति संबोधना। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजा वणिग्भ्यां वणिग्भिः इति तृतीया। वणिजे वणिग्भ्यां वणिग्भ्यः इति चतुर्थी। वणिजः वणिग्भ्यां वणिग्भ्यः इति पंचमी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजि वणिजोः वणिक्षु इति सप्तमी। तकारान्तः पुंलिङ्ग मरुत् शब्दः, मरुत् मरुतौ मरुतः इति प्रथमा। हे मरुत् हे मरुतौ हे मरुतः इति संबोधना। मरुतं मरुतौ मरुतः इति द्वितीया। मरुता मरुद्भ्यां मरुद्भिः इति तृतीया। मरुते मरुद्भ्यां मरुद्भ्यः इति चतुर्थी। मरुतः मरुद्भ्यां मरुद्भ्यः इति पंचमी। मरुतः मरुतोः मरुताम् इति षष्ठी। मरुति मरुतोः मरुत्सु इति सप्तमी। एवमेव भूभृत् शब्दः, इन्द्रजित् शब्दः, एवम् एते सर्वेपि शब्दाः भवन्ति। एवमेव अन्येषामपि शब्दानां पाठः भवति। नाम एते अन्येपि शब्दाः एवमेव मरुत् शब्दः यथा अस्ति तथैव भूभृत्, इन्द्रजित्, विश्वजित्, ददत्, दधत् एते शब्दाः भवन्ति इत्यर्थः। तकारान्तः पुंलिङ्ग दीमत् शब्दः, दीमत् दीमताम्, दीमान् दीमन्तौ दीमन्तः इति प्रथमा। हे दीमन् हे दीमन्तौ हे दीमन्तः इति संबोधना। दीमन्तं दीमन्तौ दीमतः इति द्वितीया। धीमता धीमद्भ्यां धीमद्भिः इति तृतीया। धीमते धीमद्भ्यां धीमद्भ्यः इति चतुर्थी।
धीमतः धीमद्भ्यां धीमद्भ्यः इति पंचमी, धीमतः धीमतोः धीमताम् इति षष्ठी, धीमति धीमतोः धीमत्सु इति सप्तमी। एवमेव बुद्धिमत् शब्दः, एवमेव भगवत् शब्दः, एवमेव किमस्ति कृतवत् शब्दः भवति। इदानीं वयम् अग्रिमं शब्दं पठामः। दकारान्तः पुंलिङ्ग सुहृद् शब्दः, सुहृत् सुहृदौ सुहृदः इति प्रथमा, सुहृत् सुहृदौ सुहृदः इति संबोधना, सुहृदं सुहृदौ सुहृदः इति द्वितीया, सुहृदा सुहृद्भ्यां सुहृद्भिः इति तृतीया, सुहृदे सुहृद्भ्यां सुहृद्भ्यः इति चतुर्थी, सुहृदः सुहृद्भ्यां सुहृद्भ्यः इति पंचमी, सुहृदः सुहृदोः सुहृदाम् इति षष्ठी, सुहृदी सुहृदोः सुहृत्सु इति सप्तमी। सुहृत् शब्दः पुंलिङ्गे मित्र इत्यस्मिन् अर्थे अस्ति। एवमेव दिविषद् शब्दः, शास्त्रविद् शब्दः, नमो तमो तमोनुद् शब्दः, तमोनुद् शब्दः भवति। एवमेव सुहृद् शब्दवत् एते अपि शब्दाः भवन्ति। नकारान्तः पुंलिङ्ग आत्मन् शब्दः, आत्मा आत्मानौ आत्मानः इति प्रथमा, हे आत्मन् हे आत्मानौ हे आत्मानः इति संबोधना, आत्मानम् आत्मानौ आत्मानः इति द्वितीया, आत्मना आत्मभ्याम् आत्मभिः इति तृतीया, आत्मने आत्मभ्याम् आत्मभ्यः इति चतुर्थी, आत्मनः आत्मभ्याम् आत्मभ्यः इति पंचमी, आत्मनः आत्मनोः आत्मनाम् इति षष्ठी, आत्मनि आत्मनोः आत्मसु इति सप्तमी। एवमेव ब्रह्मन् शब्दः, यज्वन् शब्दः, सुपर्वन् शब्दः, अध्वन् शब्दः आत्मन् शब्दवत् भवन्ति। नकारान्तः पुंलिङ्ग गुणिन् शब्दः, गुणी गुणिनौ गुणिनः इति प्रथमा, हे गुणिन् हे गुणिनौ हे गुणिनः इति संबोधना, गुणिनं गुणिनौ गुणिनः इति द्वितीया, गुणिना गुणिभ्यां गुणिभिः इति तृतीया, गुणिने गुणिभ्यां गुणिभ्यः इति चतुर्थी, गुणिनः गुणिभ्यां गुणिभ्यः इति पंचमी, गुणिनः गुणिनोः गुणिनाम् इति षष्ठी, गुणिनी गुणिनोः गुणिषु इति सप्तमी। एवमेव करिन् धनिन् शशिन् शब्दाः भवन्ति। तकारान्तः पुंलिङ्ग मरुत् शब्द महत् शब्दः, महान् महान्तौ महान्तः इति प्रथमा, हे महन् हे महान्तौ हे महान्तः इति संबोधना, महान्तं महान्तौ महतः इति द्वितीया, महता महद्भ्यां महद्भिः इति तृतीया, महते महद्भ्यां महद्भ्यः इति चतुर्थी, महतः महद्भ्यां महद्भ्यः इति पंचमी, महतः महतोः महताम् इति षष्ठी, महति महतोः महत्सु इति सप्तमी। नकारान्तः पुंलिङ्ग राजन् शब्दः, राजा राजानौ राजानः इति प्रथमा, हे राजन् हे राजानौ हे राजानः इति संबोधना, राजानं राजानौ राज्ञः इति द्वितीया, राज्ञा राजभ्यां राजभिः इति तृतीया, राज्ञे राजभ्यां राजभ्यः इति चतुर्थी, राज्ञः राजभ्यां राजभ्यः इति पंचमी, राज्ञः राज्ञोः राज्ञाम् इति षष्ठी, राज्ञी राजनी राज्ञोः राजसु इति सप्तमी। एवमेव मूर्धन् शब्दः, तक्षन् शब्दः, सुनामन् शब्दः, पीवन् शब्दाः, एते सर्वेपि शब्दाः राजन् शब्दवत् चलन्ति। चकारान्त स्त्रीलिङ्ग वाच् शब्दः,
वाक् वाचौ वाचः इति प्रथमा, हे वाक् हे वाचौ हे वाचः इति संबोधना, वाचं वाचौ वाचः इति द्वितीया, वाचा वाग्भ्यां वाग्भिः इति तृतीया, वाचे वाग्भ्यां वाग्भ्यः इति चतुर्थी, वाचः वाग्भ्यां वाग्भ्यः इति पंचमी, वाचः वाचोः वाचाम् इति षष्ठी, वाची वाचोः वाक्षु इति सप्तमी। जकारान्त स्त्रीलिंग सृज शब्दः, सृक् सृजौ सृजः इति प्रथमा, हे सृक् हे सृजौ हे सृजः इति संबोधना, सृजं सृजौ सृजः इति द्वितीया, सृजा सृग्भ्यां सृग्भिः इति तृतीया, सृजे सृग्भ्यां सृग्भ्यः इति चतुर्थी, सृजः सृग्भ्यां सृग्भ्यः इति पंचमी, सृजः सृजोः सृजाम् इति षष्ठी, सृजि सृजोः सृक्षु इति सप्तमी। तकारान्त स्त्रीलिंग सरित् शब्दः, सरित् सरितौ सरितः इति प्रथमा, हे सरित् हे सरितौ हे सरितः इति संबोधना, सरितं सरितौ सरितः इति द्वितीया, सरिता सरिद्भ्यां सरिद्भिः इति तृतीया, सरिते सरिद्भ्यां सरिद्भ्यः इति चतुर्थी, सरितः सरिद्भ्यां सरिद्भ्यः इति पंचमी, सरितः सरितोः सरिताम् इति षष्ठी, सरिति सरितोः सरित्सु इति सप्तमी। एवमेव हरित् एवमेव तडित् शब्दाः भवन्ति। दकारान्त स्त्रीलिंग शरद् शब्दः, शरत् शरदौ शरदः इति प्रथमा, हे शरत् हे शरदौ हे शरदः इति संबोधना, शरदं शरदौ शरदः इति द्वितीया, शरदा शरद्भ्यां शरद्भिः इति तृतीया, शरदे शरद्भ्यां शरद्भ्यः इति चतुर्थी, शरदः शरद्भ्यां शरद्भ्यः इति पंचमी, शरदः शरदोः शरदाम् इति षष्ठी, शरदि शरदोः शरत्सु इति सप्तमी। एवमेव संपद् शब्दः आपद् शब्दः मृद् शब्दाः भवन्ति। सकारान्त पुंलिंग सकारान्त नपुंसकलिंग मनस् शब्दः, मनः मनसि मनांसि इति प्रथमा, हे मनः हे मनसि हे मनांसि इति संबोधना, मनः मनसि मनांसि इति द्वितीया, मनसा मनोभ्यां मनोभिः इति तृतीया, मनसे मनोभ्यां मनोभ्यः इति चतुर्थी, मनसः मनोभ्यां मनोभ्यः इति पंचमी, मनसः मनसोः मनसाम् इति षष्ठी, मनसि मनसोः मनस्सु इति सप्तमी। एवमेव तपस् यशस् गरीयस् श्रेयस् शब्दाः मनस् शब्दवत् भवन्ति। नकारान्त नपुंसकलिंग कर्मन् शब्दः, कर्म कर्मणि कर्माणि इति प्रथमा, हे कर्मन् हे कर्म हे कर्मणि हे कर्माणि इति संबोधना, कर्म कर्मणि कर्माणि इति द्वितीया, कर्मणा कर्मभ्यां कर्मभिः इति तृतीया, कर्मणे कर्मभ्यां कर्मभ्यः इति चतुर्थी, कर्मणः कर्मभ्यां कर्मभ्यः इति पंचमी, कर्मणः कर्मणोः कर्मणाम् इति षष्ठी, कर्मणि कर्मणोः कर्मसु इति सप्तमी। एकवारं एवमेव शर्मन् शब्दः वर्मन् शब्दः वेश्यन् शब्दः भवन्ति। एते त्रयः शब्दाः अपि कर्मन् शब्दवत् भवन्ति। एषः नकारान्त नपुंसकलिंग नामन् शब्दः।
नाम नामनी नामानि इति प्रथमा हे नामन् हे नाम हे नाम्नि हे नामनि हे नामानि इति संबोधना नाम नाम्नि नामनि नामानि इति द्वितीया नाम्ना नामभ्यां नामभिः इति तृतीया नाम्ने नामभ्यां नामभ्यः इति चतुर्थी नाम्नः नामभ्यां नामभ्यः इति पंचमी नाम्नः नाम्नोः नाम्नाम् इति षष्ठी नाम्नि नामनि नाम्नोः नामसु इति सप्तमी एवं धामन् व्योमन् हेमन् शब्दाः भवन्ति। मकारान्तः पुंलिङ्ग इदं शब्दः इदानीं मया सह भवन्तः अहम् एकवारं वदामि भवन्तः अपि एकवारं वदन्तु। मकारान्तः पुंलिङ्ग इदं शब्दः मकारान्त पुंलिङ्गः इदं शब्दः अयम् इमौ इमे इति प्रथमा अयम् इमौ इमे इति प्रथमा इमम् एनम् इमौ एनौ इमान् एनान् इति द्वितीया इमम् एनम् इमौ एनौ इमान् एनान् अनेन एनेन आभ्याम् एभिः इति तृतीया अनेन एनेन आभ्याम् तृतीया अस्मै आभ्याम् एभ्यः इति चतुर्थी अस्मै आभ्याम् एभ्यः इति अस्मात् आभ्याम् एभ्यः इति पंचमी अस्मात् आभ्याम् एभ्यः इति पञ्चमी अस्य अनयोः एनयोः एषाम् इति षष्ठी अस्य अनयोः एनयोः एषाम् इति षष्ठी अस्मिन् अनयोः एनयोः एषु इति सप्तमी अस्मिन् अनयोः एनयोः एषु समीचीनम् इदं शब्दस्य अर्थः भवति अयं नाम एषः इत्यस्मिन् अर्थे एव एतस्य प्रयोगः भवति। एषः शब्दः सर्वनामशब्दः अस्ति। पुनः अद्य वयं नूतनं शब्दं पठामः। इदानीं मकारान्तस्त्रीलिङ्ग इदं शब्दः मकारान्तस्त्रीलिङ्गः इदं शब्दः मकारान्तस्त्रीलिङ्गः इदं शब्दः इयम् इमे इमाः इति प्रथमा इयम् इमे इमाः इति प्रथमा इयम् इमाः इमाम् एनाम् इमे एने इमाः एनाः इति द्वितीया इमाम् एनाम् इमे एने इमाः एनाः इमाम् एनाम् एनया अनया एनया आभ्याम् आभिः इति तृतीया अनया एनया आभ्याम् आभिः तृतीया अनया एनया आभ्याम् आभिः अस्यै आभ्याम् आभ्यः इति चतुर्थी अस्यै आभ्याम् आभ्यः अस्यै आभ्याम् आभ्यः अस्याः आभ्याम् आभ्यः इति पंचमी अस्याः आभ्याम् आभ्यः इति पञ्चमी अस्याः आभ्याम् आभ्यः इति पञ्चमी अस्याः अनयोः एनयोः आसाम् इति षष्ठी अस्याः अनयोः एनयोः आसाम् षष्ठी अस्याः अनयोः एनयोः आसाम् अस्याम् अनयोः एनयोः आसु इति सप्तमी अस्याम् अनयोः एनयोः आसु अस्याम् अनयोः एनयोः
आसन् सप्तमी समीचीनम्। अत्र स्त्रियाम् इदं शब्दस्य अर्थः भवति इयं नाम एषा इत्यस्मिन् अर्थे एतस्य प्रयोगः भवति। इयं बालिका पाठं पठति, एषा बालिका पाठं पठति, एतस्मिन् अर्थे एतस्य प्रयोगः भवति। एवमेव मकारान्त नपुंसकलिङ्ग इदं शब्दः मकारान्तनपुंसकलिङ्गः इदं शब्दः मकारान्तनपुंसकलिङ्गः इदं शब्दः इयम् इमे इमानि इति प्रथमा एकः निमिषः इदम् इमे इमानि इति प्रथमा इदं मे इमानि प्रथमा इदं मे इमानि प्रथमा इदम् एनत् इमे एने इमानि एनानि इति संबोधना इदं एतत् इमे एने इमानि एनानि य इदं एतत् इमे एने इमानि एनानि य समीचीनम्। अनेन एनेन आभ्याम् एभिः इति तृतीया अनेन एनेन आभ्यां य अनेन आभ्यां य अस्मै आभ्याम् एभ्यः इति चतुर्थी अस्मै आभ्याम् एकः इति चतुर्थी अस्मै आभ्याम् एकः अस्मात् आभ्याम् एभ्यः इति पञ्चमी अस्मात् आभ्याम् एभ्यः इति पञ्चमी अस्मात् आभ्याम् एभ्यः अस्य अनयोः एनयोः एषाम् इति षष्ठी अस्य अनयोः एनयोः एषाम् इति षष्ठी अस्य अनयोः एनयोः एषाम् अस्मिन् अनयोः एनयोः एषु इति सप्तमी अस्मिन् अनयोः एनयोः एषु इति सप्तमी अस्मिन् अनयोः एनयोः एषु इति सप्तमी इदं शब्दस्य अर्थः नपुंसी भवति एतत् इति नाम समानार्थे एतत् पुस्तकम् इदं पुस्तकम् इत्यस्मिन् अर्थे एतस्य प्रयोगः भवति। इदानीं वयं भिन्नम् एकं शब्दं पठामः। सकारान्तः पुंलिङ्ग अदस् शब्दः असौ अमू अमी इति प्रथमा असौ अमु अमी इति प्रथमा असौ अमुम् अमू अमून् इति द्वितीया अमुम् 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 अमुना अमूभ्याम् अमीभिः इति तृतीया अमुना अमूभ्याम् अमी अमुना अमूभ्याम् अमीभिः अमुष्मै अमूभ्याम् अमीभ्यः इति चतुर्थी अमुष्मै अमूभ्याम् अमीभ्यः अमुष्मै अमुष्मै अमूभ्याम् अमीभ्यः अमुष्मात् अमूभ्याम् अमीभ्यः इति पञ्चमी अमुष्मात् अमूभ्याम् अमीभ्यः अमुष्मात् अमुष्मात् अमूभ्याम् अमुष्य अमुयोः अमीषाम् इति षष्ठी अमुष्य अमुयोः अमीषाम् इति षष्ठी अमुष्य अमुयोः अमीषाम्
अमुष्मिन् अमुयोः अमीषु इति सप्तमी अमुष्मिन् अमुयोः अमुयोः पुनः एकवारम् एनं शब्दं वदामः। सकारान्तः पुंलिङ्ग अदस् शब्दः सकारान्तपुंलिङ्गः अदस्सः असौ अमु अमी इति प्रथमा असौ अमु अमि इति प्रथमा अमुम् अमु अमून् इति द्वितीया अमु अमुम् अमु अमून् या अमुम् अमु अमून् या अमुना अमूभ्याम् अमीभिः इति तृतीया अमुना अमुभ्याम् अमीः या अमुष्मै अमूभ्याम् अमीभ्यः इति चतुर्थी अमुष्मै अमुभ्याम् अमुष्मै अमुभ्याम् अमीभ्यः अमुष्मात् अमूभ्याम् अमीभ्यः इति पंचमी अमुष्मात् अमुभ्याम् अमीभ्यः अमुष्य अमुयोः अमीषाम् इति षष्ठी अमुष्य अमुयोः अमीषाम् अमुष्मिन् अमुयोः अमीषु इति सप्तमी अमुष्मिन् अमुयोः अमीषु इति सप्तमी अमुष्मिन् अमुयोः अमीषु इति सप्तमी सकारान्तस्त्रीलिङ्ग अदस् शब्दः सकारान्तस्त्रीलिङ्गः अदस् शब्दः असौ अमु अमूः इति प्रथमा असौ अमु अमुः इति प्रथमा असौ अमु अमुः इति प्रथमा अमुम् अमु अमूः इति द्वितीया अमुम् अमु अमुः इति द्वितीया अमुम् अमु अमुः इति द्वितीया अमुना अमुया अमूभ्याम् अमूभिः इति तृतीया अमुया अमुभ्याम् अमूभिः इति तृतीया अमुया अमूभ्याम् अमूभिः इति तृतीया अमुष्यै अमूभ्याम् अमूभ्यः इति चतुर्थी अमुष्यै अमूभ्याम् अमूभ्यः इति चतुर्थी अमुष्यै अमूभ्याम् अमूभ्यः इति चतुर्थी अमुष्याः अमूभ्याम् अमूभ्यः इति पंचमी अमुष्याः अमूभ्याम् अमूभ्यः इति पंचमी अमुष्याः अमूभ्याम् अमूभ्यः इति पंचमी अमुष्याः अमुयोः अमूषाम् इति षष्ठी अमुष्याः अमुयोः अमूषाम् इति षष्ठी अमुष्याः अमुयोः अमूषाम् इति षष्ठी अमुष्याम् अमुयोः अमूषु इति सप्तमी अमुष्याम् अमुष्याम् इदानीं केवलम् एकवारं वयं वदामः। एनमेव शब्दं पुनः एकवारं वदामः। सकारान्तस्त्रीलिङ्ग अदस् शब्दः असौ अमु अमूः इति प्रथमा सकारान्तस्त्रीलिङ्गः अदस् शब्दः असौ अमु प्रथमा अमुम् अमु अमूः इति द्वितीया अमुम् अमु अमुः इति तृतीया अमुया अमूभ्याम् अमूभिः इति तृतीया अमुया अमूभ्याम् अमूभ्यः
अमुष्यै अमूभ्याम् अमूभ्यः इति चतुर्थी अमुष्यै अमूभ्याम् अमूभ्यः इति अमुष्याः अमूभ्याम् अमूभ्यः इति पञ्चमी अमुष्याः अमूभ्याम् अमूभ्यः इति अमुष्याः अमुयोः अमूना अमूषाम् इति षष्ठी अमुष्याः अमुयोः अमूषाम् अमुष्याम् अमुयोः अमूषु इति सप्तमी अमुष्याम् अमुयोः अमू सकारान्त नपुंसकलिंग अदस् शब्दः सकारान्त नपुंसकलिङ्गः अदः सकारान्त नपुंसकलिङ्गः अदः अदः अमू अमूनि इति प्रथमा अदः अमू अमू अदः अमू अदः अमू अमूनि इति द्वितीया अमुना अमूभ्याम् अमीभिः इति तृतीया अमुना अमूभ्याम् अमीभ्याम् अमुना अमूभ्याम् अमुष्मै अमूभ्याम् अमीभ्यः इति चतुर्थी अमुष्मै अमूभ्याम् अमीभ्यः इति अमुष्मै अमूभ्याम् अमीभ्यः अमुष्मात् अमूभ्याम् अमीभ्यः इति पञ्चमी अमुष्मात् अमूभ्याम् अमीभ्यः इति अमुष्मात् अमूभ्याम् अमीभ्यः इति अमुष्य अमुयोः अमीषाम् इति षष्ठी अमुष्य अमुयोः अमीषाम् अमुष्य अमुयोः अमीषाम् अमुष्मिन् अमुयोः अमीषु इति सप्तमी पुनः एकवारम् एनं शब्दं वदामः सकारान्त नपुंसकलिंग अदस् शब्दः अदः अमू अमूनि इति प्रथमा अदः अमू अमूनि इति द्वितीया अमुना अमूभ्याम् अमीभिः इति तृतीया अमुष्मै अमूभ्याम् अमीभ्यः इति चतुर्थी अमुष्मात् अमूभ्याम् अमीभ्यः इति पञ्चमी अमुष्य अमुयोः अमीषाम् इति षष्ठी अमुष्मिन् अमुयोः अमीषु इति सप्तमी समीचीनम् तकारान्तः पुंलिंग भवत् शब्दः भवान् वदतु भवान् भवन्तौ भवन्तः इति प्रथमा
हे भवन् हे भवन्तौ हे भवन्तः इति संबोधना। हे भवन् हे भवन्तौ हे भवन्तः संबोधना। हे भवन् हे भवन्तौ हे भवन्तः संबोधना। भवन्तं भवन्तौ भवतः इति द्वितीया। भवन्तं भवन्तौ भवतः भवन्तं भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः इति तृतीया। भवता भवद्भ्यां भवद्भिः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः इति चतुर्थी। भवते भवद्भ्यां भवद्भ्यः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः इति पंचमी। भवतः भवद्भ्यां भवद्भ्यः इति पंचमी। भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवताम् इति षष्ठी। भवतः भवतोः भवतां भवतः भवतोः भवतां भवति भवतोः भवत्सु इति सप्तमी। भवति भवतोः भवत्सु इति सप्तमी। भवति भवतोः भवत् समीचीनम्। एनं शब्दं वयं पुनः एकवारं वदामः। तकारान्तः पुंलिङ्ग भवत् शब्दः भवान् भवन्तौ भवन्तः इति प्रथमा। भवान् भवन्तौ भवन्तः इति प्रथमा। हे भवन् हे भवन्तौ हे भवन्तः इति संबोधना। हे भवन् हे भवन्तौ हे भवन्तः इति संबोधना। भवन्तं भवन्तौ भवतः इति द्वितीया। भवन्तं भवन्तौ भवतः इति तृतीया। भवता भवद्भ्यां भवद्भिः इति तृतीया। भवता भवद्भ्यां भवद्भिः इति तृतीया। भवते भवद्भ्यां भवद्भ्यः इति चतुर्थी। भवते भवद्भ्यां भवद्भ्यः इति चतुर्थी। भवतः भवद्भ्यां भवद्भ्यः इति पंचमी। भवतः भवद्भ्यां भवद्भ्यः इति पंचमी। भवतः भवतोः भवताम् इति षष्ठी। भवतः भवतोः भवताम् इति षष्ठी। भवति भवतोः भवत्सु इति सप्तमी। भवति भवतोः भवत् इति सप्तमी। समीचीनं। भवत् शब्दस्य अर्थः भवति यु इत्यस्मिन् अर्थे भवति। यु इति वयं वदामः, किन्तु एषः युष्मत् शब्दवत् नास्ति। भवान् पठति, भवान् गच्छति एवं प्रयोगः भवति। भवान् गच्छ, भवान् पठ, एतादृशाः प्रयोगाः न भवन्ति। तच्छब्दः एव नाम एषः भवत् शब्दः। भवत् शब्दः प्रथमपुरुषे एव एतस्य प्रयोगः भवति, न तु मध्यमपुरुषे। भवत् शब्दस्य अर्थः भवति यु इत्यस्मिन् अर्थे एतस्य प्रयोगः भवति। हिंदी भाषायाम् आप इति वदन्ति। ईकारान्त स्त्रीलिंग भवती शब्दः। ईकारान्त स्त्रीलिङ्गः भवती शब्दः। ईकारान्त स्त्रीलिङ्गः भवती शब्दः। भवती भवत्यौ भवत्यः इति प्रथमा। भवती भवत्यौ भवत्यः इति प्रथमा। भवती भवत्यौ भवत्यः इति प्रथमा।
हे भवति हे भवत्यौ हे भवत्यः इति संबोधना। हे भवति हे भवत्यौ हे भवत्यः इति संबोधना। हे भवति हे भवत्यौ हे भवत्यः संबोधना। भवतीं भवत्यौ भवतीः इति द्वितीया। भवतीं भवत्यौ भवती भवती भवत्यौ भवती भवत्या भवदीभ्यां भवतीभिः इति तृतीया। भवत्या भवतीभ्यां भवतीभिः इति तृतीया। भवत्या भवतीभ्यां भवतीभिः इति तृतीया। भवत्यै भवतीभ्यां भवतीभ्यः इति चतुर्थी। भवत्यै भवतीभ्यां भवतीभ्यः इति चतुर्थी। भवत्यै भवतीभ्यां भवतीभ्यः इति चतुर्थी। भवत्याः भवतीभ्यां भवतीभ्यः इति पञ्चमी। भवत्याः भवतीभ्यां भवतीभ्यः इति पञ्चमी। भवत्याः भवतीभ्यां भवतीभ्यः इति पञ्चमी। भवत्याः भवत्योः भवतीनाम् इति षष्ठी। भवत्याः भवत्योः भवतीनाम् इति षष्ठी। भवत्याः भवत्योः भवतीनाम् इति षष्ठी। भवत्यां भवत्योः भवतीषु इति सप्तमी। भवत्यां भवत्योः भवतीषु इति सप्तमी। भवत्यां भवत्योः भवतीषु इति सप्तमी। उत्तमं। भवती शब्दः एषः सर्वनामशब्दः नास्ति, एषः ईकारान्तस्त्रीलिङ्गशब्दः अस्ति, न तु सर्वनामशब्दः एषः। अतः एतस्य सम्बोधना विभक्ति भवति एव। एवमेव भवत् शब्दस्यापि सर्वनामसंज्ञा नास्ति। अनयोः शब्दयोः संज्ञा नास्ति। एतत् स्पष्टं भवतु भवतां मनसि। पुनः एकवारम् एनं शब्दम् एकवारमेव वदामः। ईकारान्तस्त्रीलिङ्ग भवती शब्दः। ईकारान्तस्त्रीलिङ्गः भवती शब्दः। भवती भवत्यौ भवत्यः इति प्रथमा। भवती भवत्यौ भवत्यः इति प्रथमा। हे भवति हे भवत्यौ हे भवत्यः इति संबोधना। हे भवति हे भवत्यौ हे भवत्यः इति संबोधना। भवतीं भवत्यौ भवतीः इति द्वितीया। भवतीं भवत्यौ भवती इति तृतीया। भवत्या भवतीभ्यां भवतीभिः इति तृतीया। भवत्या भवतीभ्यां भवतीभिः इति तृतीया। भवत्यै भवतीभ्यां भवतीभ्यः इति चतुर्थी। भवत्यै भवतीभ्यां भवतीभ्यः इति चतुर्थी। भवत्याः भवतीभ्यां भवतीभ्यः इति पञ्चमी। भवत्याः भवतीभ्यां भवतीभ्यः। भवत्याः भवत्योः भवतीनाम् इति षष्ठी। भवत्यां भवत्योः भवत्याः भवत्योः भवतीनाम् इति षष्ठी। भवत्यां भवत्योः भवतीषु इति सप्तमी। भवत्यां
भवत्यां भवत्योः भवतीषु इति सप्तमी समीचीनम् इतोपि एकं शब्दं वयं पठामः इकारान्त पुंलिंग सखि शब्दः कारान्तपुंलिङ्गः सखिशब्दः कारान्तपुंलिङ्गः सखिशब्दः सखा सखायौ सखायः इति प्रथमा सखा सखाये सखायः इति प्रथमा सखा सखायौ सखायः इति प्रथमा हे सखे हे सखायौ हे सखायः इति संबोधना हे सखा हे सखे हे सखायौ हे सखायः इति संबोधना हे सखे हे सखायौ हे सखायः इति संबोधना सखायां सखायं सखायौ सखीन् इति द्वितीया सखायां सखायौ सखी सखायं सखायौ सखीन् इति द्वितीया सखायं सखायं सखायौ सखी पुनः सखायां सखायं सखायं सखायौ सखी सख्या सखीभ्यां सखीभिः इति तृतीया सख्या सखिभ्यां सखिभिः इति तृतीया सख्या सखिभ्यां सखिभिः इति तृतीया सख्ये सखीभ्यां सखीभ्यः इति चतुर्थी सख्ये सखिभ्यां सखिभ्यः इति चतुर्थी सख्ये सखिभ्यां सखिभ्यः इति चतुर्थी सख्युः सखीभ्यां सखीभ्यः इति पंचमी सख्यो सखीभ्यां सखीभ्यः इति पंचमी सख्यो सखीभ्यां सखीभ्यः सख्युः सख्योः सखीनाम् इति षष्ठी सख्यो सख्योः सखीनाम् इति षष्ठी सख्यो सख्योः सखीनाम् इति षष्ठी सख्यौ सख्योः सखिषु इति सप्तमी सख्यौ सख्योः सखिषु इति सप्तमी सख्यौ सख्योः सखिषु इति सप्तमी उत्तमम् एषः शब्दः सखि शब्दः पुंलिङ्गे अस्ति प्रथमा विभक्तिं वयं दृष्ट्वा सखा इति अस्ति ओहो एषः शब्दः स्त्रीलिङ्गशब्दः इति अस्माकं मनसि भवेत् किन्तु सखी शब्दः पुंलिङ्गे नाम रस्व ईकारान्त शब्दः पुंलिङ्गे अस्ति ईकारान्त शब्दः स्त्रीलिङ्गे अस्ति नाम सखी इति यत्र भवति सः शब्दः स्त्रीलिङ्गे अस्ति किन्तु रस्व इकारान्त शब्दः सखी शब्दः पुंलिङ्गे अस्ति पुनः वयम् एकवारं वदामः एषः शब्दः कश्चन विशिष्टः शब्दः अस्ति अतः पुनरेकवारं वयम् अभ्यासं कुर्मः इकारान्तः पुंलिङ्ग सखी शब्दः इकारान्तपुंलिङ्गः सखी शब्दः सखा सखायौ सखायः इति प्रथमा सखा सखायौ सखायः इति प्रथमा हे सखे हे सखायौ हे सखायः इति संबोधना हे सखे हे सखायौ हे सखायः इति संबोधना सखायं सखायौ सखीन् इति द्वितीया सखायं सखायौ सखी इति द्वितीया सख्या सखीभ्यां सखीभिः इति तृतीया सख्या सखीभ्यां सखीभिः इति तृतीया
सख्ये सखिभ्यां सखिभ्यः इति चतुर्थी सख्ये सखिभ्यां सख्युः सखिभ्यां सखिभ्यः इति पंचमी सख्युः सखिभ्यां सखिभ्यः इति पंचमी सख्युः सख्योः सखीनाम् इति षष्ठी सख्युः सख्योः सखीनां सख्यौ सख्योः सखिषु इति सप्तमी सख्युः सख्योः सखिषु सख्यौ सख्योः सखी शब्दस्य अर्थः भवति मित्र इत्यस्मिन् अर्थे भवति। यथा सुहृद् शब्दः अस्ति तथैव तस्य यः अर्थः अस्ति सः एव अर्थः एतस्यापि अस्ति। सखी शब्दस्यापि नाम पुंलिङ्गे सखी शब्दस्यापि सः एव अर्थः अस्ति। एवमेव अन्येपि शब्दाः भवन्ति, तान् शब्दान् अपि वयम् अग्रिमायां कक्षायां पठामः। पुनः इदानीं वयं धातूनां पठनम् एकवारं कुर्मः। गतासु कक्षासु वयं लोट्लकारस्य धातूनां वयम् अभ्यासं कुर्वन्तः आस्म। तदेव पुनः एकवारम् इदानीं पुनस्मारणं कृत्वा पुनः नूतनानां धातूनां पठनम् अद्य कुर्मः। इतः पूर्वं वयं लट्लकारस्य अभ्यासं कृतवन्तः। लट्लकारः कस्मिन् अर्थे भवति नाम वर्तमानकाले लट्लकारः भवति। तस्मिन् वयं धातूनाम् अभ्यासं कृतवन्तः। इदानीं वयं तानेव धातून् वयं लोट्लकारे अभ्यासं कुर्वन्तः स्मः। लोट्लकारः कस्मिन् अर्थे भवति इति अहम् उक्तवान् आसम्, 5 अर्थेषु भवति। वयम् अत्र सामान्यतया प्रार्थनार्थे स्वीकृतवन्तः। एकवारं वयं मिलित्वा अभ्यासं कुर्मः। अहं वदामि, मया सह भवन्तः अपि वदन्तु। परस्मैपदी प्रार्थनायां लोट्लकारः तु तात् ताम् अन्तु शून्यं तात् तं त आनि आव आम। परस्मैपदी प्रार्थनायां लोट्लकारः पठ व्यक्तायां वाचि पठति पठतु पठतात् पठतां पठन्तु पठ पठतात् पठतं पठत पठानि पठाव पठाम। परस्मैपदी प्रार्थनायां लोट्लकारः रक्ष पालने रक्षति रक्षतु रक्षतात् रक्षतां रक्षन्तु रक्ष रक्षतात् रक्षतं रक्षत रक्षाणि रक्षाव रक्षाम। परस्मैपदी प्रार्थनायां लोट्लकारः दृशि प्रेक्षणे पश्यति पश्यतु पश्यतात् पश्यतां पश्यन्तु पश्य पश्यतात् पश्यतं पश्यत पश्यानि पश्याव पश्याम। परस्मैपदी प्रार्थनायां लोट्लकारः गम्र्लगतौ गच्छति गच्छतु गच्छतात् गच्छतां गच्छन्तु गच्छ गच्छतात् गच्छतं गच्छत गच्छानि गच्छाव गच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः पाने पिबति पिबतु पिबतात् पिबतां पिबन्तु पिब पिबतात् पिबतं पिबत पिबानि पिबाव पिबाम। परस्मैपदी प्रार्थनायां लोट्लकारः ष्ठागतिनिवृत्तौ तिष्ठति तिष्ठतु तिष्ठतात् तिष्ठतां तिष्ठन्तु तिष्ठ तिष्ठतात् तिष्ठतं तिष्ठत तिष्ठानि तिष्ठाव तिष्ठाम। परस्मैपदी प्रार्थनायां लोट्लकारः नृति गात्रविक्षेपे नृत्यति नृत्यतु नृत्यतात् नृत्यतां नृत्यन्तु नृत्य नृत्यतात् नृत्यतं नृत्यत नृत्यानि नृत्याव नृत्याम। परस्मैपदी प्रार्थनायां लोट्लकारः भूसत्तायां भवति भवतु भवतात् भवतां भवन्तु भव भवतात् भवतं भवत भवानि भवाव भवाम।
परस्मैपदी प्रार्थनायां लोट्लकारः गै शब्दे गायति गायतु गायतात् गायतां गायन्तु गाय गायतात् गायतं गायत गायानि गायाव गायाम परस्मैपदी प्रार्थनायां लोट्लकारः जी जये जयति जयतु जयतात् जयतां जयन्तु जय जयतात् जयतं जयत जयानि जयाव जयाम परस्मैपदी प्रार्थनायां लोट्लकारः दान् दाने यच्छति यच्छतु यच्छतात् यच्छतां यच्छन्तु यच्छ यच्छतात् यच्छतं यच्छत यच्छानि यच्छाव यच्छाम परस्मैपदी प्रार्थनायां लोट्लकारः इष् इच्छायाम् इच्छति इच्छतु इच्छतात् इच्छताम् इच्छन्तु इच्छ इच्छतात् इच्छतम् इच्छत इच्छानि इच्छाव इच्छाम परस्मैपदी प्रार्थनायां लोट्लकारः पृच्छ ज्ञिप्सायां पृच्छति पृच्छतु पृच्छतात् पृच्छतां पृच्छन्तु पृच्छ पृच्छतात् पृच्छतं पृच्छत पृच्छानि पृच्छाव पृच्छामः पृच्छाम परस्मैपदी प्रार्थनायां लोट्लकारः दंश दशने दशति दशतु दशतात् दशतां दशन्तु दश दशतात् दशतं दशत दशानि दशाव दशाम परस्मैपदी प्रार्थनायां लोट्लकारः रुह बीजजन्मनि प्रादुर्भावे च रोहति रोहतु रोहतात् रोहतां रोहन्तु रोह रोहतात् रोहतं रोहत रोहानि रोहाव रोहाम परस्मैपदी प्रार्थनायां लोट्लकारः तृ प्लवनतरणयोः तरति तरतु तरतात् तरतां तरन्तु तर तरतात् तरतं तरत तराणि तराव तराम परस्मैपदी आत्मनेपदी प्रार्थनायां लोट्लकारः यथा परस्मैपदिनी धातवः भवन्ति तथैव आत्मनेपदिनी अपि धातवाः भवन्ति तान् वयम् एकवारम् इदानीं पठामः आत्मनेपदिनी विद्यमानेभ्यः धातुभ्यः एते भिन्नाः प्रत्ययाः भवन्ति तान् एकवारं वयं पठामः ताम् इताम् अन्तां स्व इथां ध्वम् ऐ आवहै आमहै पुनः एकवारं वदामः ताम् इताम् अन्तां स्व इथां ध्वम् ऐ आवहै आमहै इदानीं वयम् आत्मनेपदिनी विद्यमानान् धातून् पठामः आत्मनेपदी प्रार्थनायां लोट्लकारः वन्द अभिवादनस्तुत्योः वन्दते वन्दतां वन्देतां वन्दन्तां वन्दस्व वन्देथां वन्दध्वं वन्दै वन्दावहै वन्दामहे आत्मनेपदी प्रार्थनायां लोट्लकारः वृध वृद्धौ वर्धते वर्धतां वर्धेतां वर्धन्तां वर्धस्व वर्धेथां वर्धध्वं वर्धै वर्धावहै वर्धामहै आत्मनेपदी प्रार्थनायां लोट्लकारः शुभ दीप्तौ शोभते शोभतां शोभेतां शोभन्तां शोभस्व शोभेथां शोभध्वं शोभै शोभावहै शोभामहै आत्मनेपदी प्रार्थनायां लोट्लकारः विद सत्तायां विद्यते विद्यतां विद्येतां विद्यन्तां विद्यस्व विद्येथां विद्यध्वं विद्यै विद्यावहै विद्यामहै आत्मनेपदी प्रार्थनायां लोट्लकारः जनि प्रादुर्भावे जायते जायतां जायेतां जायन्तां जायस्व जायेथां जायध्वं जायै जायावहै जायामहै आत्मनेपदी प्रार्थनायां लोट्लकारः मृङ् प्राणत्यागे म्रियते
म्रियतां म्रियेतां म्रियन्तां म्रियस्व म्रियेथां म्रियध्वं म्रियै म्रियावहै म्रियामहै। आत्म उभयपदी प्रार्थनायां लोट्लकारः। उभयपदी नाम यः धातुः परस्मैपदी अपि भवति आत्मनेपदी अपि भवति, अतः उभयपदी धातवः भवति। एते नाम यः धातुः परस्मैपदिनी अपि अस्ति, एवमेव आत्मनेपदिनी अपि अस्ति, तादृशाः धातवः भवन्ति उभयपदी धातवः भवन्ति। तान् एकवारं वयम् इदानीं पठामः। उभयपदी प्रार्थनायां लोट्लकारः डुपचष्पाके पचति पचते पचतु पचतात् पचतां पचन्तु पच पचतात् पचतं पचत पचानि पचाव पचाम पचतां पचेतां पचन्तां पचस्व पचेथां पचध्वं पचै पचावहै पचामहै। उभयपदी प्रार्थनायां लोट्लकारः क्षिप प्रेक्षणे क्षिपति क्षिपते क्षिपतु क्षिपतात् क्षिपतां क्षिपन्तु क्षिप क्षिपतात् क्षिपतं क्षिपत क्षिपानि क्षिपाव क्षिपाम। उभयपदी प्रार्थनायां लोट्लकारः क्षिप प्रेरणे क्षिपति क्षिपते क्षिपतां क्षिपेतां क्षिपन्तां क्षिपस्व क्षिपेथां क्षिपध्वं क्षिपै क्षिपावहै क्षिपामहै। इदानीं वयम् इतः द्विवारं धातून् वदामः। अहं वदामि, अनन्तरं भवन्तः अपि वदन्तु। उभयपदी प्रार्थनायां लोट्लकारः धृ धारणे धरति धरते धरतु धरतात् धरतां धरन्तु धर धरतात् धरतं धरत धरानि धराव धराम। उभयपदी प्रार्थनायां लोट्लकारः धारणे धरति धरते धरतु धरतात् धरतां धरन्तु धर धरतात् धरतं धरत धराणि धराव धराम। उभयपदी प्रार्थनायां लोट्लकारः धारणे धरति धरते धरतु धरतात् धरतां धरन्तु धर धरतात् धरतं धरत धराणि धराव धराम। उत्तमम्। एषः एव धातुः आत्मनेपदिनी अपि भवति। नाम तत् पठामः इदानीं। धरतां धरेतां धरन्तां धरस्व धरेथां धरध्वं धरै धरावहै धरामहै। धरतां धरेतां धरन्तां धरस्व धरेथां धरध्वं धरै धरावहै धरामहै। धरतां धरेतां धरन्तां धरस्व धरेथां धरध्वं धरै धरावहै धरामहै। समीचीनम्। उभयपदी प्रार्थनायां लोट्लकारः नी प्रापणे नयति नयते नयतु नयतात् नयतां नयन्तु नय नयतात् नयतं नयत नयानि नयाव नयाम। उभयपदी प्रार्थनायां लोट्लकारः नी प्रापणे नयति नयते नयतु नयतात् नयतां नयन्तु नय नयतात् नयतं नयत नयानि नयाव नयाम। उभयपदी प्रार्थनायां लोट्लकारः प्रापणे नयति नयते नयतु नयतात् नयतां नयन्तु नय नयतात् नयतं नयत नयानि नयाव नयाम। नयतां नयेतां नयन्तां नयस्व नयेथां नयध्वं नयै नयावहै नयामहै। नयतां नयेतां नयन्तां नयस्व नयेथां नयध्वं नयै नयावहै नयामहै। नयतां नयेतां नयन्तां
नयस्व नयेथां नयध्वं नयै नयावहै नयामहै उभयपदी प्रार्थनायां लोट्लकारः कथ वाक्यप्रबन्धे कथयति कथयते कथयतु कथयतां कथयतु कथयतात् कथयतां कथयन्तु कथय कथयतात् कथयतं कथयत कथयानि कथयाव कथयाम। उभयपदी प्रार्थनायां लोट्लकारः कथ वाक्यप्रबन्धे कथयति कथयते कथयतु कथयतात् कथयतां कथयन्तु कथय कथयतात् कथयतं कथयत कथयानि कथयाव कथयाम। उभयपदी प्रार्थनायां लोट्लकारः कथ वाक्यप्रबन्धे कथयति कथयते कथयतु कथयतात् कथयतां कथयन्तु कथय कथयतात् कथयतं कथयत कथयानि कथयाव कथयाम। कथयतां कथयेतां कथयन्तां कथयस्व कथयेथां कथयध्वं कथयै कथयावहै कथयामहै। उभयपदी प्रार्थनायां लोट्लकारः कथ वाक्यप्रबन्धे कथयति कथयते कथयतां कथयेतां कथयन्तां कथयस्व कथयेथां कथयध्वं कथयै कथयावहै कथयामहै। कथयतां कथयेतां कथयन्तां कथयस्व कथयेथां कथयध्वं कथयै कथयावहै कथयामहै। उत्तमम्। उभयपदी प्रार्थनायां लोट्लकारः भक्ष अदने भक्षति भक्षते भक्षतां भक्षेतां भक्षन्तां भक्षस्व भक्षेयाथां भक्षध्वं भक्षै भक्षावहै भक्षामहै। उभयपदी प्रार्थनायां लोट्लकारः भक्त अदने भक्षयति भक्षयते भक्षयतां भक्षयेतां भक्षयन्तां भक्षयस्व भक्षयेथां भक्षयध्वं भक्षयै भक्षयावहै भक्षयामहै। भक्षयतां भक्षयेतां भक्षयन्तां भक्षयस्व भक्षयेथां भक्षयध्वं भक्षयै भक्षयावहै भक्षयामहै। भक्ष भक्षयतु भक्षयतां भक्षयतु भक्षयतात् भक्षयतां भक्षयन्तु भक्षय भक्षयतात् भक्षयतं भक्षयत भक्षयानि भक्षयाव भक्षयाम। भक्षयतु भक्षयतात् भक्षयतां भक्षयन्तु भक्षय भक्षयतात् भक्षयतं भक्षयत भक्षयानि भक्षयाव भक्षयाम। पुनः भक्षयतु भक्षयतात् भक्षयतां भक्षयन्तु भक्षय भक्षयतात् भक्षयतं भक्षयत भक्षयानि भक्षयाव भक्षयाम। समीचीनम्। उभयपदी प्रार्थनायां लोट्लकारः चुरस्ते चुरस्ते ये चोरयति चोरयते चोरयतु चोरयतात् चोरयतां चोरयन्तु चोरय चोरयतात् चोरयतं चोरयत चोरयानि चोरयाव चोरयाम। चोर उभयपदी प्रार्थनायां लोट्लकारः ये चोरयति चोरयते चोरयतु चोरयतात् चोरयतां चोरयन्तु चोरय चोरयतात् चोरयतं चोरयत चोरयाणि चोरयाव चोरयाम। उभयपदी प्रार्थनायां लोट्लकारः ये चोरयति चोरयते
चोरयति चोरयतु चोरयता चोरयतां चोरय चोरयता चोरयतं चोरयत चोरयाणि चोरयाव चोरयामः। उत्तमम्। चोरयतां चोरयेतां चोरयन्तां चोरयस्व चोरयेथां चोरयध्वं चोरयानि चोरयाव चोरयाम चोरयायै चोरयावहै चोरयामहै। दोषः अस्ति। चोरयतां चोरयेतां चोरयन्तां चोरयस्व चोरयेथां चोरयध्वं चोरयै चोरयै चोरयावहै चोरयामहै। चोरयतां चोरयेतां चोरयन्तां चोरयस्व चोरयेथां चोरयध्वं चोरयानि चोरयै चोरयै चोरयावहै चोरयामहै। उत्तमम्। उभयपदी प्रार्थनायां लोट्लकारः तुल उन्माने तोलयति तोलयते तोलयतु तोलयतात् तोलयतां तोलयन्तु तोलय तोलयतात् तोलयतं तोलयत तोलयानि तोलयाव तोलयाम। उभयपदी प्रार्थनायां लोट्लकारः तुल उन्माने तोलयति तोलयते तोलयतु तोलयतात् तोलयतां तोलयन्तु तोलय तोलयतात् तोलयतं तोलयत तोलयानि तोलयानि तोलयाव तोलयाम। तोलयतु तोलयतात् तोलयतां तोलयन्तु तोलयतात् तोलयतं तोलयत तोलयानि तोलयाव तोलयाम। तोलयतां तोलयेतां तोलयन्तां तोलयस्व तोलयेथां तोलयध्वं तोलयै तोलयावहै तोलयामहै। तोलयतां तोलयेतां तोलयन्तां तोलयस्व तोलयेथां तोलयध्वं तोलयै तोलयावहै तोलयामहै। तोलयतां तोलयेतां तोलयन्तां तोलयस्व तोलयेथां तोलयध्वं तोलयै तोलयावहै तोलयामहै। समीचीनं। तुल उन्माने एतस्य उन्माने इत्यस्य कः अर्थः नाम यद्वयं तोलनं कुर्मः नाम तोलन अधुना 1 kg अस्ति वा 2 kg अस्ति वा इति वयं तोलनं कुर्मः तदेव भवति तोलयति इत्यस्मिन् अर्थे अस्ति। उन्माने इति भवति। इतोपि एकं धातुं वयं पठामः। उभयपदी प्रार्थनायां लोट्लकारः तड आघाते ताडयति ताडयते ताडयतु ताडयता ताडयतां ताडयन्तु ताडय ताडयतात् ताडयतं ताडयत ताडयानि ताडयाव ताडयाम। उभयपदी प्रार्थनायां लोट्लकारः तड आघाते ताडयति ताडयते ताडयतु ताडयतात् ताडयतां ताडयन्तु ताडय ताडयतात् ताडयतं ताडयत ताडयानि ताडयाव ताडयाम। ताडयतु ताडयतात् ताडयतां ताडयन्तु ताडय ताडयतात् ताडयतं ताडयत ताडयानि ताडयाव ताडयाम। उत्तमम्। ताडयतां ताडयेतां ताडयन्तां ताडयस्व ताडयेथां ताडयध्वं ताडयै ताडयावहै ताडयामहै। ताडयतां ताडयेतां ताडयन्तां ताडयस्व ताडयेथां ताडयध्वं ताडयै ताडयावहै ताडयामहै। ताडयतां ताडयेतां ताडयन्तां ताडयस्व ताडयेथां ताडयध्वं ताडयै ताडयावहै ताडयामहै। समीचीनम्।
उभयपदी प्रार्थनायां लोट्लकारः पुरी आप्यायने पूरयति पूरयते पूरयतु पूरयतात् पूरयतां पूरयन्तु पूरय पूरयतात् पूरयतं पूरयत पूरयानि पूरयाव पूरयाम। उभयपदी प्रार्थनायां लोट्लकारः पुरी आप्यायने पूरयति पूरयते पूरयतु पूरयतात् पूरयतां पूरयन्तु पूरयतात् पूरयतं पूरयत पूरयानि पूरयाम पूरयाव पूरयाम पूरयतु पूरयतात् पूरयतां पूरयन्तु पूरय पूरयतात् पूरयतं पूरयत पूरयानि पूरयाम पूरयाम। उत्तमम्। पूरयतां पूरयेतां पूरयन्तां पूरयस्व पूरयेथां पूरयध्वं पूरयै पूरयावहै पूरयामहै। पूरयतां पूरयेतां पूरयन्तां पूरयस्व पूरयेतां पूरयध्वं पूरयावहै पूरयामहै। पूरयतां पूरयेतां पूरयन्तां पूरयस्व पूरयेतां पूरयध्वं पूरयै पूरयावहै पूरयामहै। समीचीनम्। अद्य वयम् एतावत्पर्यन्तं धातूनां कण्ठस्थीकरणं वयं कृतवन्तः। इतोपि विद्यमानान् अन्यान् धातून् वयम् अग्रिमायां कक्षायां वयं पठामः। वयं शान्तिमन्त्रं वदामः। शान्तिमन्त्रेण कक्षामत्र समापयामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। राम राम राम। पुनर्मिलामः। शुभरात्रिः।